भगवान गणेश का यह धन आकर्षण मंत्र सिर्फ एक बार भी सुन लिया तो बेशुमार धन दौलत खुद चलकर आएगा, क्योंकि यह उस गणपति बप्पा का चमत्कारी धन आकर्षण मंत्र है जिनके पास रत्नों की नदियां बहती हैं, जिनके हाथों में स्वयं धन की देवी लक्ष्मी विराजती है। भगवान गणेश का यह स्वरूप सिंदूर रंग में चमकता कमल पर विराजमान होकर भक्तों को ऐसा वरदान देते हैं जिससे सोया हुआ भाग्य का ताला तुरंत खुल जाता है। भक्तों, इस मंत्र में इतनी शक्ति है कि जीवन में बेशुमार धन दौलत स्वतः चलकर आता है, सभी रुकावटें हट जाती है और माता लक्ष्मी स्थायी रूप से वास करती हैं। अगर आप भी इस मंत्र उच्चारण पाठ में शामिल होकर जीवन भर विघ्न बाधाओं से दूर रहकर धन दौलत से परिपूर्ण रहने की कामना करते हैं तो आप सत्य कर्म करते रहें और 11 से 21 दिन तक नित्य दिन जब भी आपको मौका मिले इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुने। भगवान गणेश जी की कृपा से आपको भी बेशुमार धन दौलत शीघ्र प्राप्त होगा। भक्तों, सच्चे मन और सच्ची श्रद्धा से पूरा श्रवण करें, आपकी सभी मनोकामनाओं की पूर्ति बप्पा शीघ्र करेंगे। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं। मयूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमीष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। सिन्दूरवर्णं कमलासनस्थं मोदप्रदं सन्ततमिष्टदं तं हस्ते निधिं रत्नमयं वहन्तं भजामि लक्ष्म्याः परिसेवितं तम्। ॐ ह्रीं श्रीं क्लीं गजाननाय महायशसे महाधनप्रदाय स्वाहा। अगर आपको यह मंत्र प्रभावी लगा हो तो मंत्र को लाइक करें, शेयर करें। चैनल को सब्सक्राइब करते समय दरबार की घंटी को एक बार जरूर बजाएं और धैर्य के साथ सही कर्म करते हुए भगवान गणेश पर भरोसा रखें। आपकी सभी मनोकामनाओं की पूर्ति बहुत जल्द होगी भक्तों।